अत्यंत अनुकूल शुभफलावाप्तिसिद्धिरस्तु। यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गला तया संस्करणा पुंसां सर्वतो जयमङ्गलम्। विष्णुं शशिवर्णं चतुर्भुजं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेर्गृह्यकं स्मरामि। यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयार्धोतिर्ध्रुवाणि धर्मजन्ममा अनन्या चिन्तयन्तो मां ये जनाः पर्यवासते तेषां नित्याभियुक्तानां योगक्षेमं नमाम्यहम्। स्मृते सकलकल्याणभावनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलायतरं हरिः। नावस्तेषां जयस्तेषां ततस्तेषां पराभवः। येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सुमनस्ये वदन्तस्य कपिलो गजकर्णिवः लम्बोदरस्य विकटो विकटराजो विनायकः। भूमते दुर्गणाध्यक्षो बालचन्द्रो गजाननः। वक्रतुण्डस्तोर्पकर्णो हिरण्यस्कन्धपूर्वजः। षोडशैतानि नामानि यः पठेत् शृणुया जपेत्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। अकीर्तिदार्थसिद्ध्यर्थं पूजितो यः सुरैरपि तस्मै श्रीमन्महागणाधिपतये नमः। प्रार्थनापूर्वक नमस्कारं समर्पयामि। आजम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय गोविन्दाय नमः। विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करेशाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः धनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषाम् अविरोधेन ब्रह्मकर्म समारभे। देवी गायत्री कुन्दप्राणायामे विनियोगः। ॐ भूः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ नत्यं ॐ नत्यगर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। भूमा ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो सोपार्थसमस्तचतुर्दक्षेद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं यजमानस्य गोत्रोद्धवस्य नामधेयस्य पद्मनाभगोत्रोद्धवस्य रवीन्द्रनाथनामधेयस्य सुधाधर्मनामधेयस्य कुमारस्य केशवनामधेयस्य मधुमतीनामधेयस्याः नागमोक्षिता नामधेयस्याः అందరూ గోత్రం చెప్పాలంటే లేట్ అవుతుంది. అన్నిగా భావించకుండా ఈ గోత్రం దేవుడు అని ఒకసారి చెప్తారు. నేను చెప్పింది చెప్పండి. మమ అస్మాకం సహకుటుంబానా సహాంధవానా సపరివారానా క్షేమ స్థైర్య ధైర్య విజయ వీర్య అభయ
आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम जातक रीत्या गोचार रीत्या नवग्रह दोष नवग्रह बाधा सिद्ध्यर्थं मम आध्यात्मिक आदिभौतिक आदिदैविक तापत्रय सिद्ध्यर्थं भूमि अंतरिक्ष दिव्य महोत्पाद दुःस्वप्न दुष्यगुण दोष परिहार सिद्ध्यर्थं मम गृहेषु अष्टलक्ष्मी निवास सिद्ध्यर्थं श्री महालक्ष्मी अनुग्रहेण धनकनक वस्तुवाहन अष्टैश्वर्य कोशागारादि धन संपूर्णता सिद्ध्यर्थं मम शरीर आरोग्यता फल सिद्ध्यर्थं महाशिवरात्रि पर्वदिन काले नागलांबिका देवी समेत श्री नागलिंगेश्वर स्वामी देवता तीर्थर्थं सकल तीर्थाधिपति सकल देवता कलश आराधना अभिषेक महोत्सवाख्यं कर्म करिष्ये आदौ निर्विघ्नेन परिसम अवाप्यर्थं महागणाधिपति पूजां च करिष्ये समाश्रितः मूले ततस्थितो ब्रह्मा मध्ये मातृगणास्मृता क्षोदसागरः सर्वे सप्तदेवा वदन्धरा वेदोऽथैर्वेदः सामवेदोऽख्यथर्वणः सर्वे कलसां समाश्रिताः कलशेषु धावति पवित्रे परिशिच्यते यज्ञेषु वर्तते आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपोऽन्नमापो मृतमापः सम्राडापो विराडापः स्वराटापश्चन्दागस्यापो ज्योतिगस्यापो यजोगस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवरापवो यज्ञमने देवा भूतावने सरस्वते नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु भागीरथी च विख्याता पंचगंगा प्रकीर्तिता देवं संप्रोक्ष पुनरस्नासु चक्षुः पुनः प्राणमेहनो देहि पश्येम सूर्यमच्छन्दे स्वस्ति यो शिवतमानस्तस्य भाते देहनः उषदेव मातरः नस्मार्गमावो यस्य क्षया यजिन्वथा शुद्धोदकस्नानं समर्पयामि शुद्धाचमनीयं समर्पयामि वस्त्रम् अभिवस्त्रासुवसनान्विषाभिदेन सुदुघाभिस्सान्विदिनो देवसोमा महागणाधिपतये नमः महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वागी साध्य सुमनसः सर्व अर्थानां उपक्रमे
यं नत्वा कृत कृत्यासुः तप्नमामि गजाननं विघ्नेश्वरो वीराय शुक्लमाल्यां आभराय च ईशपुत्राय देवाय कलानां पतये नमः। स्वामिनः मंत्रपुष्पं समर्पयामि। प्रदक्षिण नमस्कारान् साष्टांग नमस्कारान् अनेक कोटि नमस्कारान् समर्पयामि। चत्रमास्तादयामि ताम्राभ्यां विदयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वान्नारोहयामि रथान्नारोहयामि मूषिकान्नारोहयामि। समस्त राजोपचार शक्तोपचार भक्तोपचार वैद्योपचार मंत्रोपचार श्रद्धोपचार पूजा नमस्कारान् समर्पयामि। न्यूनं सम्पूर्णतां याति सत्यं वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा परिपूर्णं तदस्तु ते। ध्यान आवाहनादि षोडशोपचार पूजन भगवान् सर्वात्मकः सर्वं श्री महागणाधिपति देवता सुप्रीता सुप्रसन्ना मनोहर्ता वरदा भवन्तु। यजमानस्य सहकुटुम्बानां सर्वे भक्तजनानां महागणाधिपति अनुग्रह प्रसाद फलसिद्धिरस्तु तथास्तु। यज्ञेन यज्ञमयं देवाः तानि धर्माणि प्रथमान्यासन् महिमानस्रन्देऽत्र पूर्वे साध्यासन्ति देवाः। गणपतिं यथास्थानं यथासुखं प्रवेशयामि शोभनार्थे क्षेमाय पुनरा आगमनाय च। पूर्वोक्तायं विशेषण विशिष्टायां शुभदिनो अस्य कलशस्य सकल तीर्थाधिपति देवता आवाहन षोडश उपचार पूजाञ्च करिष्ये। अस्मिन् कलशे यमं मे वरुण श्रुतिः वपञ्चाच मृडय कामवस्तुराजने तत्त्वायां ब्रह्मणा मुन्दमानस्तुराचास्ते यजमानो हविद्भिः। अस्मिन् कलशे वरुणमावाहयामि स्थापयामि पूजयामि। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमाने स्वाहा। कलशे श्री लक्ष्मी गणाधिपतिमावाहयामि स्थापयामि पूजयामि। लक्ष्मेण समायुधये आलेन हर्तुमापन्ने प्रियाया हि सहस्रयभ्राश्च वसनः बालुस्वेकसिकद्रुकः सरो विषुवर्णैः चास्ते नुतरास्तवा सुब्रह्मण्यों सुब्रह्मण्यो देवसेना समेत शिवकार्तिकेय सुब्रह्मण्येश्वर स्वामी देवता मावाहयामि स्थापयामि पूजयामि। निवेशयन्नमृतं मध्यञ्जायेन सवितार्थेना देवो याति भुवना विपश्यन् इन्दूतं वृणेमहे होतारं विश्ववेदसं यज्ञस्य सुकृतं कद्रुद्राय प्रददसे मेदिष्ठमाशनं यथे शक्तमगं हृदे। देवता प्रत्यधिदेवता सहिता सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। आव्याय स्वतमे दुते विश्वतः सोमवृष्टयो आवाजस्य संगते स्वने सोमा अब्रवीतं दर्विश्वा निवेदना चक्षुशम्भो मापस्य विश्वभेषजी गौरेमि मायुषनिलानि दक्षत्येकपदेत्युपदेशाचतुष्पदे पदे नमपदे बभूरिषि सहस्राक्षरा परमे व्योमन्ने। देवता प्रत्यधिदेवता सहिता चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि। मूर्धादिवक्त्रपुष्पदे पृथिव्या अयं मागुण्डेतागुंसि शिन्वते पृथिवी भवानक्षरा निवेशने शानशब्दसप्तथाः क्षेत्रशब्दनावयवं हितेनेव दयामहे शुम्भूषयित्वासनामडातीदृशे। देवता प्रत्यधिदेवता सहिता अंगारकग्रहमावाहयामि स्थापयामि पूजयामि। प्रजगागर्ह्य नमिष्ठापूर्ते सुगुंसुते धामयं च स्वापितरयेवानमन्वादागुंसे त्वयिदन्तमेदम् इदं विश्वर्वचक्रमे त्रेधानजते पदोडपस्य पागुंसरे सहस्रसेनुषा पुरुषः सहस्राक्षसहस्रपाद सतोरं विश्वदोरुत्वा तिष्ठदशाङ्गुलं। देवता प्रत्यधिदेवता सहिता भुजग्रहमावाहयामि स्थापयामि पूजयामि। बृहस्पते अपेधर्या अर्हाद्विवद्विधाधिकृतमज्जनेषु यतिरेच्छवसन्तप्रजातदस्मासु द्रविणं देहि चित्रं ब्रह्मजज्ञानं प्रथमं पुरस्तात्मसेमस्सुरुजो वेन आवः बुद्ध्या उर्मास्तिष्ठा सदस्ययानि मनसश्च विवः इन्द्रं गो विस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः